श्री परमात्मने नमः। अथाष्टादशोऽध्यायः। अर्जुन उवाच, संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्। त्यागस्य च हृषीकेश पृथक् केशी निषूदन। श्री भगवान् उवाच, काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः। सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवद्द्वितीयके कर्म प्राहुर्मनीषिणः। यज्ञदान तपः कर्म न त्याज्य मिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरत सत्तम। त्यागो हि पुरुषव्याघ्र त्रिविधः संप्रकीर्तितः। यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानि इति मे पार्थ निश्चितं मतमुत्तमं। नियतस्य तु संन्यासः कर्मणो नोपपद्यते। मोहात् तस्य परित्यागस्तामसः परिकीर्तितः। दुःखमित्येव यत् कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत् कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलञ्चैव स त्यागः सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशले नानुसज्जते। त्यागी सत्त्वसमाविष्टो मेधावी शिनसंचयः। नहि देहभर्ता शक्यं त्यक्तुं कर्माणि यशेषतः। यस्तु कर्मफलत्यागी स त्यागी इत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवति त्यागिनां प्रीत्य न तु संन्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे। सांख्यकृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणां। अधिष्ठानं तथा कर्ता कर्णं च पृथक् विधं। विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। शरीरवाङ्मनोभिर्यत्कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तार महात्मानं केवलं तु यः पश्यति अकृतबुद्धित्वा न स पश्यति दुर्मतिः। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते। हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना। करणं कर्म कर्तेति त्रिविधः कर्मसङ्ग्रहः। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः। प्रोच्यते गुणसङ्ख्यानि यथावश्नु तान्यपि। सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तद्ज्ञानं विधि सात्विकं। पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तद्ज्ञानं विधि राजसं। यत् तु कृत्स्न वदेकस्मिन् कार्ये सक्तमहेतुकम्। अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतं। नियतं सङ्गरहितमरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते। यत् तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम्। अनुबन्धं क्षयं हिंसा मनवेक्ष्य च पौरुषं। मोहादारभ्यते कर्म यत्तत् तामसमुच्यते। मुक्तसङ्गो अनहंवादी धृति उत्साहसमन्वितः। सिद्ध्यसिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते। रागी कर्मफलप्रेप्सुर्लुब्धो हिंसात्मको अशुचिः। हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। अयुक्तः प्राकृतः स्तब्धः शठो अनैष्कृतिको अलसः। विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु। प्रोच्यमानम् अशेषेण पृथक्त्वेन धनञ्जय। प्रवृत्तिञ्च निवृत्तिञ्च कार्याकारे भयाभये। बन्धं मोक्षञ्च या वेति बुद्धि सा पार्थ सात्विकी। यया धर्ममधर्मञ्च
कार्यम चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। धृत्या यया धारयते मनः प्राणेन्द्रियक्रियः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी। यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी। सुखं तु इदानीं त्रिविधं शरणु मे भर्तृशव अभ्यासात् रमते यत्र दुःखान्तञ्च निगच्छति। यत्तदग्रे विखम्यव परिणामे अमृतोपमं तत्सुखं सात्विकं प्रोक्त महात्मबुद्धि प्रसादजम्। विषयेन्द्रिय संयोगाद् यत्तदग्रे अमृतोपमं परिणामे विखम्यव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामस मुदाहृतम्। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मण क्षत्रिय विषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः शमो दमस्तपः शौचं ख्यान्तिरार्जमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्षं युद्धे चाप्यपलायनं दानमीश्वरभावश्च ख्यात्रं कर्म स्वभावजं कृषि गौरक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। स्वे स्वे कर्मणि अभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु। यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम्। सहजं कर्म कौन्तेय सद्दोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृता। असक्तबुद्धिः सर्वत्र जितात्मा विगतस्प्रेह नैष्कर्म्यसिद्धिं परमां संन्यासेनाधिगच्छति। सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोधमे समासे नैव कौन्तेय निष्ठा ज्ञानस्य या परः। बुद्ध्या विशुद्ध्या युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयांस्त्यक्त्वा रागद्वेषौ व्युद्धस्य च। विविक्तसेवी लघ्वासी यत्त वाक्काय मानसः ध्यान योग परो नित्यं वैराग्यं स मुपाश्रितः। अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शांतो ब्रह्म भूयाय कल्पते। ब्रह्मभूतः प्रसन्नात्मा न शोचति न कांक्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां। भक्त्या मामभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। सर्वकर्माणि अपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम्। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्त सततं भव। मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत् त्वम् अहङ्कारान् न श्रोष्यसि विनङ्क्षसि।
यद अहंकार आश्रित्य न योत्स्य इति मन्यसे मिथ्येष व्यवसायस्ते प्रकृति स्वाम नियोक्षति। स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं नेष्यसि यन्मोहात् करिष्यसि अवश्योऽपि तत्। ईश्वरः सर्वभूतानां हृदयदेशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायां। तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमर्शैतद्देशेषेण यथेष्यसि तथा कुरु। सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टो असि मे दृढमिति ततो वक्षामि ते हितम्। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामेव अवश्यसि सत्यं ते प्रियजाने प्रियो असि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां यो अभ्यसूयति। य इमं परमं गुह्यं मद्भक्तेषु अभिधास्यति भक्तिं मयि परां कृत्वा मामेव अवश्यति असंशयः। न च तस्माद् मनुष्येषु कश्चिन् मे प्रियकृतमः भविता न च मे तस्माद् धन्यः प्रियतरो भुवि। अध्येष्यते य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाह मिष्टः स्यामिति मे मतिः। श्रद्धावानन सूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां। कच्चिद्देत श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोह प्रनष्टस्ते धनञ्जय। अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देह करिष्ये वचनं तव। संजय उवाच इत्यहं वासुदेवस्य पार्थश्रितमहात्मनः संवादमम श्रवश मद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवानेतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं। राजन् संस्मृत्य संस्मृत्य संवाद मिममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः। तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्दुर्वा नीतिर् मतिर् मम। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णसंवादे मोक्षसन्यासयोगो नाम अष्टादशो अध्यायः।